नमो नमः। हिमसंस्कृतवार्तायां भवतां सर्वेषां स्वागतम्। अहमस्मि कमलशर्मा। सम्प्रति मुख्यवार्ताः श्रूयन्ताम्। प्रधानमन्त्री नरेन्द्रमोदी G7 शिखरसम्मेलने भागं ग्रहीतुम् अद्य इटलीदेशं गमिष्यति। विश्व आर्थिकमञ्चेन प्रकाशिते वैश्विक लिङ्ग अन्तर्सूचकाङ्के भारतं 89-तमं स्थानं प्राप्तवान्। 18तमः मुम्बै अन्ताराष्ट्रीय चलच्चित्रमहोत्सवः MIFF 15 दिनाङ्कात् 21 दिनाङ्कपर्यन्तं मुम्बैनगरे भविष्यति। सूचनाप्रसारणमन्त्रालयेन अन्ताराष्ट्रीय योगदिवसस्य मीडिया पुरस्कारस्य तृतीयसंस्करणस्य घोषणा कृता। मन्त्रालयेन उक्तं यत् अस्मिन् वर्षे AYDMS इत्यन्तर्गतं 3 वर्षेषु 33 पुरस्काराः प्रदत्ताः भविष्यन्ति। हिमाचलप्रदेश विधानसभायाः उपनिर्वाचनेषु निर्वाचितानां 6 विधायकानां शपथग्रहणम् अभवत्। विधानसभाध्यक्षः कुलदीपसिंह पठानिया बुधवासरे राज्यविधानसभापरिसरे पदस्य गोपनीयतायाः च शपथं दत्तवान्। हिमाचलप्रदेशस्य मुख्यमन्त्री सुखविन्दर सिंह सुक्खुः उक्तवान् यत् शीघ्रमेव सहस्रशः लाभार्थिभ्यः 4,000 रूप्यकाणि मासिककोषधनं प्रदास्यते। इति वार्ताः। अधिकविस्ताराय अस्माकम् अन्तर्जालपुटकं himsanskrit.com इति पश्यन्तु। जयतु संस्कृतं, जयतु भारतम्।